नमस्काराः बन्धवः। यः अत सातत्यगमने इत्यस्य धातोः सर्वेषु लकारेषु रूपाणि निगदितानि। अद्य तदग्रे ग्रन्थः पठ्यते। अग्रे ग्रन्थः अस्ति वद व्रज हलन्तस्याचः इति सूत्रमस्ति। इदं सूत्रं वृद्धि विधायकम् अस्ति। अस्य सूत्रस्य अर्थः स्पष्टीकरणीयः। सूत्रे अस्मिन् पदद्वयं वर्तते। वद व्रज हलन्तस्य इति षष्ठ्येकवचनान्तम् एकं पदम्, अचः इत्यपि षष्ठ्येकवचनान्तं पदम्। अंगस्य इत्यधिकारे सूत्रमिदं वर्तते। सिचि वृद्धिः परस्मैपदेषु इति पूर्वसूत्रम् अस्ति। तत् सम्पूर्णम् अनुवर्तते। तदनन्तरम् अस्य सूत्रस्य अर्थः एवं संजायते। वदेः व्रजेः हलन्तस्य च अंगस्य अचः स्थाने वृद्धिः स्यात् सिचि परस्मैपदेषु। अत्र सूत्रे वद व्रज हलन्तस्य इत्यस्मिन् पदे समाहारद्वन्द्वो वर्तते। वदश्च व्रजश्च हलन्तश्च तेषां समाहारः इति वद व्रज हलन्तम् तस्य अंगस्य इत्यस्य विशेषणम् एतत्। अंगस्य इत्यनेन सह द्वन्द्वघटकस्य प्रत्येकम् अन्वयः कर्तव्यः। अर्थात् वदेः अंगस्य, व्रजेः अंगस्य, हलन्तस्य च अंगस्य अवयवः यः अच्। अंगस्य इत्यत्रया षष्ठी सा अवयवावयविभाव संबंधे अस्ति। अतः अंगावयवः यः अच् तस्य अचः। अचः इत्यत्रया षष्ठी सा स्थाने योगा वर्तते। तस्य अचः स्थाने वृद्धिः स्यात्। सिचि वृद्धिः परस्मैपदेषु इत्यतः वृद्धिः इति पदम् आगतम् अस्ति। कुत्र स्यात्? परस्मैपद परे सिचि। परस्मैपदे सिचि अर्थात् परस्मै पदं परः यस्मात् तादृशे सिचि परतः। अर्थः स्पष्टः जाता। वद धातोः अंगस्य अचः वृद्धि भवति परस्मैपद परे सिचि। व्रज धातोः अंगस्य वृद्धिर्भवति परस्मैपद परे सिचि। हलन्तस्य धातोः अंगस्य वृद्धिर्भवति परस्मैपद परे सिचि इति सूत्रार्थो वर्तते। इति प्राप्ते अनेन सूत्रेण वृद्धिः प्राप्नोति। कुत्र? इति अनेन सूत्रेण प्राप्ते माने वृद्धौ प्राप्तायां। कुत्र? कस्मिन् प्रयोगे? वृद्धौ प्राप्तायां। प्रयोगाः अग्रे दर्श्यन्ते मा भवान् अतीत् इत्यादौ। अत धातोः लुङितु रूपाणि उक्तानि। आतीत, आतिष्ठाम, आतिषुः, आतिः, आतिष्ठम, आतिष्ठ, आतिशम, आतिष्व, आतिष्म। तेषु प्रयोगेषु यदि वद व्रज हलन्तस्य अचः इति सूत्रेण धातोः अत धातोः अचः अकारस्य वृद्धिः भवति अपि तदापि तदेव रूपं भविष्यति आतीत।
यदि अग्रिमेण सूत्रेण नेति इत्यनेन वृद्धि निषेधः कथ्यते तेन सूत्रेण यदि वृद्धि निषेधोपि भवति तदापि तदेव रूपं भविष्यति। अतः स्वप्रयोगः अनयोः सूत्रयोः उदाहरणतया न दर्शितः। यतो हि आतीत इत्यत्र वृद्धौ सत्याम् अपि वृद्धौ असत्याम् अपि रूपे कश्चन विशेषो नास्ति। यतो हि यदि धातोः अत धातोः अचः अकारस्य वृद्धिर्भविष्यति तर्हि अकारस्य स्थाने वृद्धिः आकारः भविष्यति। तस्य आकारस्य आडागमस्य आकारेण सह आटश्च इति वृद्धौ सत्यां द्वयोः आकारयोः स्थाने एकः आकारः आदेशः भविष्यति। तदा किं रूपं सेत्स्यति? आतीत इत्येव। यदि वदब्रज हलन्तस्याचः इति सूत्रेण प्राप्तायाः वृद्धेः अग्रिमेण नेति इति सूत्रेण निषेधः करिष्यते तदापि स एव रूपः सिद्धः तदेव रूपं सिद्धं भविष्यति। किम्? आतीत। कथम्? अत धातोः अकारस्य आटः आकारेण सह वृद्धौ आटश्च इति सूत्रेण आत इति रूपं भविष्यति। तत्र अग्रे इट् सिचः सकारः अतिवादयः प्रत्ययाः एतेषां योगेन तान्येव रूपाणि भविष्यन्ति आतीत आतिष्ठाम् आतिशुः। अतः ते प्रयोगाः अनयोः सूत्रयोः उदाहरणतया न दर्शिताः। कुत्र वृद्धौ सत्याम् असत्यां रूपभेदो भविष्यति तदर्थम् उक्तं माङः प्रयोगे। जानन्ति भवन्तः माङः प्रयोगे धातोः सर्वान् लकारान् बाधित्वा लुङ् एव लकारो भवति माङ् लुङ् इति सूत्रेण। माङः प्रयोगे यदा लुङ् लकारः भवति तदा लुङ् लङ् लृङ् छोडुदात्तः इति सूत्रेण प्राप्तस्य अटः अथवा आड्जादीनाम् इति सूत्रेण प्राप्तस्य आटः निषेधो भवति न माङ् योगे। माङ् योगे अडाटौ न स्तः। अडाटोः अभावे वृद्धौ सत्यां रूपं पृथक् भविष्यति वृद्धौ असत्यां रूपं पृथक् भविष्यति। अतः मां घटितः प्रयोगः अनयोः सूत्रयोः उदाहरणतया प्रदर्शितः। मा भवान् अतीत इति लक्ष्यम् अस्ति अनयोः सूत्रयोः। तत्र सूत्रार्थः घटनीयः। माङः प्रयोगे माङ् लुङ् इति सूत्रेण अत धातोः लुङि लकारे नो माङ् योगे इति सूत्रेण आडागमस्य निषेधे लुङः स्थाने प्रथम पुरुषैकवचने परस्मै पदे तिपि तिपः सार्वधातुकत्वात् प्राप्तं शपं बाधित्वा चलि लुङि इति चलि प्रत्यये चलौ कृते अचलेः स्थाने चलेः सिच् इति शयादेशे शिचः बलाद्यार्धातुकत्वात् इडागमे तेः इकारस्य इतश्च इति लोपे तकारस्य अप्रिक्त संज्ञायां तस्य अस्ति सिजो प्रिक्ते इति ईडागमे किं रूपं जातम्? अत इ स इ त। अत्र परस्मै पद परकः सिच वर्तते। परस्मै पद संज्ञकः प्रत्ययः अस्ति तिप् तत्परकः सिच वर्तते इस इडागम सहितः तस्मिन् परे हलन्तो धातुः अस्ति। अत धातुः तकारान्त तस्य धातोः अंगस्य अवयवः अच वर्तते अकारः तस्य अकारस्य वदब्रज हलन्तस्याचः इति सूत्रेण वृद्धिः प्राप्ता अस्ति। यदि अत्र वृद्धिः स्यात् तदा अकारस्य स्थाने आकारः आदेशः स्यात् तदा किं रूपं भवेत्? आतीत। किन्तु तन्निष्टम्। अतः अत्र वृद्धेः हलन्त लक्षणायाः वृद्धेः निषेधः क्रियते
अग्रिमेण सूत्रेण इति उक्तम इति प्राप्ते बदब्रज हलन्तस्याचः इति सूत्रेण मा भवान अतीत अत्र अतीत इति प्रयोगे अतः अकारस्य वृद्धौ प्राप्तायां तन्निषेधार्थं सूत्रमस्ति नेति अत्रापि पदद्वयं न इति न इति अव्ययम् इति सप्तम्यन्तम् सिचि वृद्धि परस्मै पदेषु इति सूत्रात् सिचि इति अनुवर्तनीयम् सिचि इति विशेष्यम् इति विशेषणम् तस्मिन् वर्णग्रहणे सप्तम्यन्ते तदादि विधिर्भवति यस्मिन् विधिस्तदादा वल्ग्रहणे अतः इति इत्यस्य अर्थो भवति इडादौ इडादिः यः सिच तस्मिन् सिचि परे परस्मै पद पर कह यह इडादिः सिच तस्मिन् सिचि परे हलन्त लक्षणायाः वृद्धेः निषेधो भवति बदब्रज हलन्तस्याचः इति सूत्रेण या हलन्त लक्षणा वृद्धिः प्राप्ता सा वृद्धिः न भवति कुत्र न भवति इडादौ सिचि परे न भवति अतः परिशेषतः हलन्त लक्षणा वृद्धिः अनिडादौ सिचि एव भवति यत्र सिच शेट वर्तते यह धातुः शेट अस्ति तस्य धातोः अचः वृद्धेः नेति इत्यनेन निषेधो भवति तस्य धातोः अचः वृद्धिर्न भवति यह धातुः अनिट भवति तस्य धातोः अचः बदब्रज हलन्तस्याचः इत्यनेन हलन्त लक्षणा वृद्धिर्भवति अत्र अतीत इति प्रयोगे इडादिः सिच वर्तते अत धातुः शेट अस्ति अतः सिचः इडागमो भवति इडागमे कृते इस इति रूपम् अस्ति परस्मै पद परकः अत्र इडादिः सिच अस्ति इस तस्मिन् परे अत धातोः वृद्धेः नेति इति सूत्रेण निषेधः कृतः वृद्धेः निषेधे सति अतः अकारः एव तिष्ठति आकारादेशो न भवति अतः किं रूपं जायते अतीत मा भवान अतीत मा भवन्तौ अतिष्ठाम मा भवन्तः अतिषुः मा त्वम् अतीः मा युवाम अतिष्ठम मा यूयम अतिष्ठ मा अहम अतिशम मा आवाम अतिष्व मा वयम अतिष्म रूपाणि सिद्ध्यन्ति भवद्भिः प्रश्नः उपस्थापनीयः बदब्रज हलन्तस्याचः इति सूत्रे कः प्रश्नः हलन्तस्य अचः वृद्धिः क्रियते इति सूत्रेण बदब्रजौ एतौ अपि धातु हलन्तौ एव स्तः वद दकारान्तः ब्रज जकारान्तः हलन्तत्वादेव अनयोः अपि वृद्धिर्भविष्यति पुनः हलन्तात् पृथक् बदब्रजोः ग्रहणं सूत्रे किमर्थं कृतम् अस्ति इति प्रश्नः विपठिषुभिः उपस्थापनीयः अस्ति प्रश्नः किम् अस्ति अस्य प्रश्नस्य उत्तरम् हलन्तलक्षणायाः वृद्धेः नेति इति सूत्रेण इडादौ सिचि परे निषेधो भवति यदि बदब्रज ग्रहणं पृथक्तया न क्रियते हलन्तत्वेनैव अस्य हलन्तत्वेनैव अनयोः धात्वोः वृद्धिः भविष्यति इति मन्यते तर्हि तस्याः प्राप्तायाः वृद्धेः नेति इत्यनेन निषेधो भविष्यति
किंच नेति इति यत्र निषेधः भवति तत्र अग्रे वृद्धि विकल्पार्थं सूत्रं वर्तते अतो हलादेर लघु। अनेन सूत्रेण किं भवति? हलादि यो धातुः तस्य यः लघुः अकारः तस्य अकारस्य विकल्पेन वृद्धिर्भवति इडादौ परस्मैपद परके सिचि। ज्ञातम्? परस्मैपद परे इडादौ सिचि नेटि इति प्राप्तं निषेधं बाधित्वा विकल्पेन वृद्धिर्भवति। कस्य? हलादेः धातोः लघोः अकारस्य। वदब्रजौ हलादि धातु स्तः तयोः हलाद्योः धातोः लघुः अकारः अस्ति। वद धातौ अकारः दकारात् पूर्वः, ब्रज धातौ अपि अकारः जकारात् पूर्वः, स च अकारः लघुः अस्ति। वद ब्रजोः धातोः यः लघुः अकारः तस्य अकारस्य इडादौ सिचि इमौ धातु सेटौ स्तः। सिचः इडागमो भवति। इडादौ सिचि परे विकल्पेन वृद्धिः प्राप्ता भवति। ताम विकल्पेन प्राप्तां वृद्धिं बाधित्वा नित्य वृद्ध्यर्थम अस्मिन् सूत्रे अनयोः धातुओः पृथक्तया ग्रहणं कृतम्। हलन्तात् पृथक् अनयोः धातुओः ग्रहणेन किं भवति? हलन्त लक्षणायाः वृद्धेः निट् इत्यनेन निषेधे कृते तं निषेधं बाधित्वा अतो हलादेर्लघोः इत्यनेन यः वृद्धि विकल्पः प्राप्नोति तं वृद्धि विकल्पं बाधित्वा नित्यमेव वृद्धिर्भवति अनेन सूत्रेण। एतदर्थम् अनयोः पृथक्तया ग्रहणं कृतम्। अतः वद धातोः लुङि अवादीत् एकमेव रूपं भवति। ब्रज धातोः अब्राजीत् एकमेव रूपं भवति। अन्यथा रूपद्वयं स्यात्। विकल्पेन वृद्धौ सत्यां तत्परिहारार्थम् अनयोः ग्रहणं वर्तते। अतः एव नेति इति सूत्रेण वद धातोः ब्रज धातोः प्राप्तायाः वृद्धेः निषेधो न भवति, केवलं हलन्त लक्षणायाः एव वृद्धेः निषेधो भवति। एवं च मन्ये अनयोः द्वयोः अपि सूत्रयोः अर्थः स्पष्टः संजातः। अग्रे चिति संज्ञाने इति धातुः वर्तते। इदित् धातुः अस्ति। इदित्वं श्विदिदो निष्ठायाम् इति विकल्पार्थं पूर्वमपि उक्तमेव। चित् धातुः लघुपदः अस्ति। अन्त्यः वर्णः अस्ति तकारः, तस्मात् पूर्वः अस्ति लघुः इकारः। अतः शबादौ प्रत्यये परतः पुगन्त लघुपदस्य च इत्यनेन चितः इकारस्य उपधायाः गुणो भवति एकारः। अतः लटि लटितिपि शपि चितः गुणे कृते रूपं भवति चेतति। लटि रूपाणि भवन्ति चेतति चेततः चेतन्ति चेतसि चेतथः चेतथ चेतामि चेतावः चेतामः। लिटि प्रथम पुरुषैक वचने निटः स्थाने तिवादेशे तिपः नलि आदेशे नलि अनुबंध लोपे चित अ इत्यत्र धातुर्द्वित्वे चित चित अ हलादिशेषे ची चित अ नलि परे चितः उपधायाः इकारस्य गुणे चिचेत। अत्र लिटि तेप शिप मिप एते ये त्रयः प्रत्ययाः सन्ति पितः तेषु एव परतः गुणो भवति।
अन्ये ये प्रत्ययाः सन्ति ते अपितः सन्ति, द्विवचन संज्ञकाः बहुवचन संज्ञकाः सर्वे प्रत्ययाः अपितः सन्ति, अपित्वात् ते कितो भवन्ति, असंयोगा लिट् कित्, असंयोगात् परः अपित् लिट् कित् स्यात्, कित्वात् किंति च इति गुण निषेधो भवति, अतः द्विवचने बहुवचने च गुणो न भवति। अतः रूपाणि भवन्ति चिचेत चिचिततुः चिचितुः चिचेतिथ चिचितथुः चिचित चिचेत चिचितिव चिचितिम। लुटि तासि प्रत्यय परे सुगंत लघुपथ गुणो भविष्यति, तासः इदागमो भवति। अतः लुटि रूपाणि भवन्ति चेतिता चेतितारौ चेतितारः चेतितासि चेतितास्थः चेतितास्थ चेतितास्मि चेतितास्वः चेतितास्मः। एवमेव लिटि अपि से प्रत्यये परे सुगंत लघुपद गुणो भवति, गुणे कृते स्य प्रत्ययस्य सकारस्य आदेश प्रत्ययो इति इतः परत्वात् मूर्धन्यादेशो भवति। अतः रूपाणि भवन्ति चेतिष्यति चेतिष्यतः चेतिष्यन्ति चेतिष्यसि चेतिष्यथः चेतिष्यथ चेतिष्यामि चेतिष्यावः चेतिष्यामः। लोटि चेततु चेततात् चेतताम् चेतन्तु चेत चेततात् चेततम् चेतत चेतानि चेताव चेताम। लङि अचेतत् अचेतताम् अचेतन् अचेतः अचेततम् अचेतत अचेतम् अचेताव अचेताम। विधिलिङि चेतेत् चेतेताम् चेतेयुः चेतेः चेतेतम् चेतेत चेतेयम् चेतेव चेतेम। आशीर्लिङि चित्यात् चित्यास्ताम् चित्यासुः चित्याः चित्यास्तम् चित्यास्त चित्यासम् चित्यास्व चित्यास्म। आशीर्लिङि याशुट् कित् भवति, किदासीसी आसीसी लिंगो याशुट् कित् स्यात्, कित्वात् तस्मिन् परे पुगन्त लघुपद गुणस्य किंति च इति निषेधो भवति। अतएव चित्यात् इत्यादि निरूपाणि भवन्ति। लुङि अडागमे प्रथम पुरुषैक वचने तिपि तिपः सार्वधातुकत्वात् शपं प्राप्तं बाधित्वा चलौ चलेः सिचि सिचः इडागमे तेः इकारस्य लोपे अप्रिक्तत्वात् ईडागमे ईट इति इति सिचः सकारस्य लोपे सिज लोप एकादेशे सिद्धो वाच्यः इति वार्तिक बलेन सिज लोपस्य सकार लोपस्य असिद्धत्वाभावात् इकारस्य ईकारस्य च स्थाने सवर्ण दीर्घः एकादेशो भवति। सिचि परे चितः इकारस्य पुगन्त लघुपद गुणो भवति, अतः रूपं भवति अचेतीत्। एवं लुङि रूपाणि भवन्ति अचेतीत् अचेतिष्टाम् अचेतिषुः अचेतीः अचेतिष्टम् अचेतिष्ट अचेतिषम् अचेतिष्व अचेतिष्म। लिङि अचेतिष्यत् अचेतिष्यताम् अचेतिष्यन् अचेतिष्यः अचेतिष्यतम् अचेतिष्यत अचेतिष्यम् अचेतिष्याव अचेतिष्याम। अत्रैव पाठविरामो भवतु। ओम शांति शांति शांति।